श्रीविष्णु अष्टोत्तरशतनामस्तोत्रम्। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुजिष्णुवषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोदभासितो रसको नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो वीरतो रावणारिरमापतिः वैकुण्ठवासी वसुमान धन्दो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सवर्गः सर्ववीत सर्वशरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मोहदो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो हैच्युतो मधुसूदनः सोमः सूर्याग्निनयनो नरसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हैग्रीवो जीतरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यानाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विपेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुजिष्णुवषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोदभासितो रसको नरो नारायणो हरिः। हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः। वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो वीरतो रावणारिरमापतिः। वैकुण्ठवासी वसुमान धन्दो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सवर्गः सर्ववीत सर्वशरण्यः साधुवल्लभः। कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा। जानकीवल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा। शेषशायी पन्नगारी वाहनो विष्टरस्रवः। माधवो मथुरानाथो मोहदो मोहनाशनः। दैत्यारिः पुण्डरीकाक्षो हैच्युतो मधुसूदनः। सोमः सूर्याग्निनयनो नरसिंहो भक्तवत्सलः। नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः। हैग्रीवो जीतरिपुरूपेन्द्रो रुक्मिणीपतिः। सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः। यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः। इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं। सर्वपापहरं पुण्यं विष्णोरमिततेजसः। दुःखदारिद्र्यदौर्भाग्यानाशनं सुखवर्धनं। सर्वसम्पत्करं सौम्यं महापातकनाशनं। प्रातरुत्थाय विपेन्द्र पठेदेकाग्रमानसः। तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः। यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुजिष्णुवषट्कारो देवदेवो वृषाकपिः। दामोदरो दीनबन्धुरादिदेवोदितेः सुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः। परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोदभासितोरस्को नरो नारायणो हरिः। हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः। वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो वीरतो रावणारिरमापतिः। वैकुण्ठवासी वसुमान धन्दो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सवर्गः सर्ववीत सर्वशरण्यः साधुवल्लभः। कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा। जानकीवल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा। शेषशायी पन्नगारी वाहनो विष्टरस्रवः। माधवो मथुरानाथो मोहदो मोहनाशनः। दैत्यारिः पुण्डरीकाक्षो हैच्युतो मधुसूदनः। सोमः सूर्याग्निनयनो नरसिंहो भक्तवत्सलः। नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः। हैग्रीवो जीतरिपुरूपेन्द्रो रुक्मिणीपतिः। सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः। यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः। इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं। सर्वपापहरं पुण्यं विष्णोरमिततेजसः। दुःखदारिद्र्यदौर्भाग्यानाशनं सुखवर्धनं। सर्वसम्पत्करं सौम्यं महापातकनाशनं। प्रातरुत्थाय विपेन्द्र पठेदेकाग्रमानसः। तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः। यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुजिष्णुवषट्कारो देवदेवो वृषाकपिः। दामोदरो दीनबन्धुरादिदेवोदितेः सुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः। परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोदभासितो रसको नरो नारायणो हरिः। हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः। वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो वीरतो रावणारिरमापतिः। वैकुण्ठवासी वसुमान धन्दो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सवर्गः सर्ववीतः सर्वशरण्यः साधुवल्लभः। कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा। जानकीवल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा। शेषशायी पन्नगारी वाहनो विष्टरस्रवः। माधवो मथुरानाथो मोहदो मोहनाशनः। दैत्यारिः पुण्डरीकाक्षो हैच्युतो मधुसूदनः। सोमः सूर्याग्निनयनो नरसिंहो भक्तवत्सलः। नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः। हैग्रीवो जीतरिपुरूपेन्द्रो रुक्मिणीपतिः। सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः। यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः। इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं। सर्वपापहरं पुण्यं विष्णोरमिततेजसः। दुःखदारिद्र्यदौर्भाग्यानाशनं सुखवर्धनं। सर्वसम्पत्करं सौम्यं महापातकनाशनं। प्रातरुत्थाय विपेन्द्र पठेदेकाग्रमानसः। तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः। यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुजिष्णुवषट्कारो देवदेवो वृषाकपिः। दामोदरो दीनबन्धुरादिदेवोदितेः सुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः। परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोदभासितो रसको नरो नारायणो हरिः। हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः। वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो वीरतो रावणारिरमापतिः। वैकुण्ठवासी वसुमान धन्दो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सवर्गः सर्ववीत सर्वशरण्यः साधुवल्लभः। कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा। जानकीवल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा। शेषशायी पन्नगारी वाहनो विष्टरस्रवः। माधवो मथुरानाथो मोहदो मोहनाशनः। दैत्यारिः पुण्डरीकाक्षो हैच्युतो मधुसूदनः। सोमः सूर्याग्निनयनो नरसिंहो भक्तवत्सलः। नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः। हैग्रीवो जीतरिपुरूपेन्द्रो रुक्मिणीपतिः। सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः। यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः। इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं। सर्वपापहरं पुण्यं विष्णोरमिततेजसः। दुःखदारिद्र्यदौर्भाग्यानाशनं सुखवर्धनं। सर्वसम्पत्करं सौम्यं महापातकनाशनं। प्रातरुत्थाय विपेन्द्र पठेदेकाग्रमानसः। तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः। यस्य श्रवणमात्रेण नरो नारायणो भवेत्। विष्णुजिष्णुवषट्कारो देवदेवो वृषाकपिः। दामोदरो दीनबन्धुरादिदेवोदितेः सुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः। परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोदभासितो रसको नरो नारायणो हरिः। हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः। ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः। वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो वीरतो रावणारिरमापतिः। वैकुण्ठवासी वसुमान धन्दो धरणीधरः। धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सवर्गः सर्ववीत सर्वशरण्यः साधुवल्लभः। कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिहा। जानकीवल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा। शेषशायी पन्नगारी वाहनो विष्टरस्रवः। माधवो मथुरानाथो मोहदो मोहनाशनः। दैत्यारिः पुण्डरीकाक्षो हैच्युतो मधुसूदनः। सोमः सूर्याग्निनयनो नरसिंहो भक्तवत्सलः। नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः। हैग्रीवो जीतरिपुरूपेन्द्रो रुक्मिणीपतिः। सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः। यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः। इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं। सर्वपापहरं पुण्यं विष्णोरमिततेजसः। दुःखदारिद्र्यदौर्भाग्यानाशनं सुखवर्धनं। सर्वसम्पत्करं सौम्यं महापातकनाशनं। प्रातरुत्थाय विपेन्द्र पठेदेकाग्रमानसः। तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। अष्टोत्तरशतं नाम्नां विष्णोरतुलतेजसः। यस्य श्रवणमात्रेण तस्मान्नरो नारायणो भवेत्। विष्णुजिष्णुवषट्कारो देवदेवो वृषाकपिः दामोदरो दीनबन्धुरादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोदभासितो रसको नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतोमुखः हृषीकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो वीरतो रावणारिरमापतिः वैकुण्ठवासी वसुमान धन्दो धरणीधरः धर्मेशो धरणीनाथो ध्येयो धर्मभृतां वरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सवर्गः सर्ववीतः सर्वशरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकीवल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवः माधवो मथुरानाथो मोहदो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो हैच्युतो मधुसूदनः सोमः सूर्याग्निनयनो नरसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हैग्रीवो जितरिपुरूपेन्द्रो रुक्मिणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः सौम्यः सौम्यप्रदः स्रष्टा विश्वक्सेनो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्ति राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्नामष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यानाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विपेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमाप्नुयात्। इति श्रीपद्मपुराणे उत्तरखण्डे श्रीविष्णो अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।